द्वितीयस्कन्धः अथ चतुर्दशोऽध्यायः 14th chapter from sloka 1. श्रीशुक उवाच निशम्य कौशारविनोपवर्णिता हरे कथां कारणसुकरात्मनः पुनः स पप्रच्छ तमुद्यताञ्जलिः न चाति तृप्तो विदुरो धृतव्रतः विदुर उवाच तेनैव तु मुनिश्रेष्ठ हरिणा यज्ञमूर्तिना आदिदैत्यो हिरण्याक्षः त इत्यनुशुश्रुव तस्य चोद्धरत क्षोणीं स्वदंष्ट्राग्रेण लीलया दैत्यराजस्य च ब्रह्मन् कस्मादेतोरभून्मृदः मैत्रेय उवाच साधु वीरत्वया पृष्टम् अवतार कथां हरेः यत्त्वं पृच्छसि मर्त्यानां मृत्युपाशविशातनी मैत्रेय उवाच ययोत्तानपदः पुत्रः मुनिना गीतयार्भकः मृत्यो कृत्यैव मूर्ध्यङ्घ्रिं मारुरोह हरेः पदम् अथात्रापि हिता सोऽयं श्रुतो मे वर्णितः पुरा ब्रह्मणा देवदेवेन देवानाम् अनुपृच्छत
यतिर्दाक्षायणी क्षत्तः मारीचं कश्यपं पतिम् अपत्यकामा च कमे सन्ध्यायां हृच्छयार्दिता इष्ट्वाङ्घ्रिजिह्वं पसया पयसा पुरुषं यजुषां पतिम् निम्लोचत्यर्क आसीनम् अज्ञगारे समाहितम् दितिरुवाच एष मां त्वत्कृते विद्वन् काम आतशरासनः दुनोति दीना विक्रम्य रम्भामिव मतङ्गजः तद्भवान् दह्यमानायां सपत्नीनां समृद्धिभिः प्रजावतीना भद्रं ते मय्या युक्तामनुग्रहम् भर्तर्याप्तो रुमानायां लोकानाविशते यशः पतिर्भवद्विदो यासां प्रजया ननु जायते पुरा पितानो भगवान् दक्षो दुहित्रिवत्सलः संवृणीत वरं वत्सा इत्यपृच्छत नः पृथक् विदित्वात्मजानाम्नो भावं सन्तान भावनः त्रयोदशा ददातासां यास्ते शीलमनुव्रताः
अथ मे कुरु कल्याण कामं कञ्जविलोचनः कामं कञ्जविलोचन आर्तोपसर्पणं भूमन्नमोघं हि महीयसी इति तां वीरमारीचः कृपणा बहुभाषिणी प्रत्याहानुनयन् वाचा प्रवृद्धानन्दकष्मलाम् एष तेऽहं विधास्यामि प्रियं भीरु यदिच्छसि तस्या कामं न कुर्यात् सिद्धिः त्रैवर्गिके यतः सर्वाश्रमानुपादाय स्वाश्रमेण कलत्रवान् व्यसनार्णवमत्येति जलयानैर्यथार्णवम् यामाहुरात्मनो ह्यर्धं श्रेयस्कामस्य मानिनी यस्यां स्वधुरमध्यस्य पुमां शरति विज्वरः यामाश्रित्येन्द्रियारातीन् दुर्जयानि तराश्रमैः वयं जयेम येनाभिः न स्युं दुर्गपतिर्यथा न वयं प्रभवस्तां त्वाम् अनुकर्तुं गृहेश्वरी अप्यायुषा वा कार्ष्णेन ये चान्ये गुणकृत्नवः
अथापि काममेतं ते प्रजात्ये करवाण्यलम् अथापि काममेतं ते प्रजात्ये करवाण्यलम् अथापि काममेतं ते प्रजात्ये करवाण्यलम् यथा मां नातिवोचन्ति मुहूर्तं प्रतिपालय मां नातिवोचन्ति मुहूर्तं प्रतिपालय यथा मां नातिवोचन्ति मुहूर्तं प्रतिपालय अथापि काममेतं ते प्रजात्ये करवाण्यलम् यथा मां नातिवोचन्ति मुहूर्तं प्रतिपालय एषा घोरतमा वेला घोराणां घोरदर्शना एषा घोरतमा वेला घोराणां घोरदर्शना एषा घोरतमा वेला घोराणां घोरदर्शना चरन्ति यस्या भूतानि भूतेशानुचराणि चरन्ति यस्यां भूतानि भूतेशानुचराणि चरन्ति यस्यां भूतानि भूतेशानुचराणि एषा घोरतमा वेला घोराणां घोरदर्शना चरन्ति यस्यां भूतानि भूतेशानुचराणि एतस्यां साध्विसन्ध्यायां भगवान् भूतभावनः एतस्यां साध्विसन्ध्यायां भगवान् भूतभावनः एतस्यां साध्विसन्ध्यायां भगवान् भूतभावनः परितः भूतः पश्यद्भिः वृषेणाटति भूतराट् श्मशानचक्राणि लधूलिधूप्रविकीर्ण विद्योतजटाकलापः भस्मावकुण्ठामलरुक्मदेहः देवस्त्रिभिः पश्यति देवरस्ते पश्यति देवरस्ते पश्यति देवरस्ते चक्राणि लघूलिधूलिधूम्रविकीर्ण विद्योतजटाकलापः भस्मावकुण्ठामलरुक्मदेहः पश्यति देवरस्ते न यस्य लोके स्वजनः परो वा यस्य लोके सुजनः परो वा यस्य लोके सुजनः परो वा नात्यादृतो नोत कश्चित् विगर्ह्यः नात्यादृतो नोत कश्चित् विगर्ह्यः नात्यादृतो नोत कश्चित् विगर्ह्यः वयं व्रतैर्यच्छरणापविद्धाम् आशास्महे जाबत भुक्तभोगान् श्रीहरये नमः। श्री हरे नमः। श्री हरे